देवान्यो विश्वा जातानि परिता बभूजोमसनो अस्यो वयं स्याम कटयोरयिनाम् ॐ सनो भङ्गर्जनिता सविधाता दामानि वेद भुवनानि विश्वा यत्र देवामृतमानशाना स्मृतिये धामन्न धैर्ययन्ता ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देव वयुनानि विद्वान् ययोदस्माजुरान्नमेनो भुविष्टान्ते नम युक्तिं विधेम अग्निमीले पुरोहितं यज्ञस्य देवमृद्विजं होतारं रत्नदातमम् ॐ सनः पीतेव सूनवे सूपायनो भव सचस्वानः स्वस्वये ॐ स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यदितिरनन्वनः स्वस्ति पूषा असुरो ददातु नः स्वस्ति द्यावा पृथिवी सुचेतना ॐ स्वस्यै वायुमुपद्रवामहै सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्यै स्वस्यै आदित्यासो भवन्तु नः ॐ विश्वे देवानो अद्या स्वस्यै वैश्वानरो वसुरद्भिः स्वस्यै देवा अवन्तुर्भवः स्वस्यै स्वस्ति नो रुद्र पार्वं हसः शन्न इंद्राग्नि भवतामहोभिः शन्न इंद्रा वरुणा रातहव्या शमिन्द्रा सोमा सुविताय शन्योः शन्न इंद्रा पूषाना वाजसातौ ॐ शन्नो भगः शयुः नः